उत्तरप्रदेशस्य वाराणस्यां जायमानस्य G20 विकासमन्त्री समूहोपवेशनस्य अद्य द्वितीयः दिवसः अस्ति। प्रधानमन्त्री नरेन्द्र मोदी अद्य दृश्यश्रव्यपरान्तर्जालमाध्यमेन उपवेशनम् एतत् सम्बोधयिष्यति। सम्मेलने स्थायी विकास लक्ष्यानि, पर्यावरणानुकूल जीवनस्तरं च प्राप्तुं विचारविमर्शः भविष्यति। G20 इत्येतस्य समूहस्य आंकिकीयार्थव्यवस्था कार्यसमूहस्य त्रिदिवसीया सभा अद्य प्रभृति पुणेनगरे आरभ्यते। अत्र आंकिकीयाधारभूतसंरचनायाः विषये, अर्थव्यवस्थेत्यादीनां च विषयेषु चर्चा भविष्यति। अथ सर्वोच्च लेखापरीक्षा संस्था इत्यस्य 20 संलग्नता समूहस्य उपवेशनमपि अद्य प्रभृति गोवानगरे आरभ्यते। अद्य हिमाचल प्रदेश यात्रायां भाजपा दलाध्यक्षः JP नड्डा हमीरपुरे सह दलीय नेत्री कार्यकर्तृभिः सह राजनीति विषयकं विचारमन्थनं करिष्यति। नूरपुर नगरे जनसभाम् अपि सम्बोधयिष्यति भाजपा दलाध्यक्षः। गुजरात राज्ये विपर्जोय चक्रवात कारणात् सञ्चेतना जून मासस्य 15 दिनाङ्के अपराह्न यावत् कच्छ तटम् अतिक्रान्तं स्यात्। एतेन चक्रवातेन प्रभावित क्षेत्रेषु सुरक्षित स्थाने भवितुं जनाः आहूताः। ऋतुविभागपक्षतः अरब सागरे मत्स्यपालनं जून मासस्य 15 दिनाङ्कं यावत् पूर्णतः निरसनाय आह्वानम्। भारतीय महिला हॉकी दलेन कनिष्ठवर्गीयः ऐषमः एशिया चषकः विजितः। अन्तिमे निर्णायके च द्वन्द्वे भारतेन दक्षिण कोरिया दलं 2-1 इति गोलाङ्क अन्तरालेन पराजितम्। भारतीय दलेन एतस्यां प्रतियोगितायां भव्यं प्रदर्शनं कृतम्। प्रधानमन्त्रिणा महिला दलीयः विजयः एषः प्रशंसितः। तथा च ऐषमः फ्रेंच ओपन इत्येतस्याः टेनिस प्रतियोगितायाः अन्तिमे द्वन्द्वे सर्बिया देशस्य टेनिस क्रीडकः नोवाक जोकोविच इत्येषः रोमाञ्चपूर्णं विजयं प्राप्तवान्। सः कैस्पर रूड इत्येतं पराजितवान्। अभिवादये, अहमस्मि हेमलता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तृतीकृताः। उत्तर प्रदेशस्य वाराणस्यां जायमानस्य G20 विकासमन्त्री समूहोपवेशनस्य अद्य द्वितीयः दिवसः अस्ति। प्रधानमन्त्री नरेन्द्र मोदी अद्य दृश्यश्रव्यपरान्तर्जालमाध्यमेन उपवेशनमेतत् सम्बोधयिष्यति। सम्मेलने स्थायी विकास लक्ष्याणि, पर्यावरणानुकूल जीवनस्तरं च प्राप्तुं विचारविमर्शः भविष्यति। एतस्मिन् समुपवेशने 200 वैदेशिकप्रतिनिधयः भागं गृह्णन्ति। G20 इत्यस्य समूहस्य विकासमन्त्रिणः वाराणस्यां स्थितस्य नमो घाट इत्यस्य भ्रमणं कृतवन्तः। ततः भारतीय सांस्कृतिक नृत्यस्य आनन्दम् अनुभूतवन्तः। अस्मिन् अवसरे विदेशमन्त्री डॉक्टर S जयशंकरः अपि उपस्थितः आसीत्। विदेशमन्त्री डॉक्टर S जयशंकरः G20 इत्येतस्य समूहस्य प्रतिनिधिभिः सह वाराणस्यां गंगा नीराजने अपि सम्मिलितः अभवत्। डॉक्टर S जयशंकरः G20 इत्येतस्य उपवेशनस्य आरम्भात् पूर्वं वाराणस्याः काशी विद्यापीठे भारतीय विदेशनीतेः उद्देश्य वैशिष्ट्य विषय समाश्रितायां संगोष्ठ्यां भागं गृहीतवान्। विदेशमन्त्री उक्तवान् यत् भारतेन प्राकृतिक विपदासु अनेक देशानां साहाय्यं कृतम्, अपि च विदेशेषु निवसत्सु भारतीय नागरिकेषु विश्वासः अपि अस्ति यत् संकटकाले भारतीय प्रशासनं तेषाम् उद्धाराय नूनं कार्यरतं स्यात् इति। पिछले 9 साल में अगर देखें, जब नेपाल में भूकंप हुआ, जब यमन में लड़ाई हुई, जब श्रीलंका में बारिश के कारण उनको बहुत नुकसान पहुंचाया गया, जब म्यांमार में तूफान हुआ, जब अभी तुर्की में जब भूकंप हुआ, तो आप देखिए कि जब भी दुनिया में जो संकटें होती हैं, मोदी सरकार एक तो दुनिया की
दुनिया के लिए भला करती है, दुनिया की मदद की ओर कदम उठाती है, पर सबसे ज्यादा हमारे जो लोग जो बाहर जो जाते हैं, हमारे नागरिक जो जाते हैं, आज उनके मन में है कि भाई कहीं भी हो, कुछ भी संकट है, हम अपने देश पर विश्वास कर सकते हैं और ये बहुत बड़ी बात है। G20 इत्यस्य आंकिकीयार्थव्यवस्था कार्यकारी समूहस्य त्रिदिवसीयम् उपवेशनम् अद्य प्रभृति पुणे इत्यत्र आरब्धं भविष्यति। अस्मिन् सत्रे आंकिकीय सार्वजनिक संरचना, आंकिकीय सार्वजनिकार्थ व्यवस्थायां सुरक्षा, आंकिकीय कौशलम् इति त्रिषु प्रमुख विषयेषु विचारः भविष्यति। केन्द्रीय सूचना प्रौद्योगिकी राज्यमन्त्री राजीव चन्द्रशेखरः उपवेशनस्य उद्घाटनं करिष्यति। आयोजनस्य पार्श्वे एव ग्लोबल डिजिटल पब्लिक इंफ्रास्ट्रक्चर इत्यस्य अपि आयोजनं भविष्यति। G20 इत्यस्य सदस्याः अतिथिदेशाः अन्ताराष्ट्रिय संघटनानि च प्राथमिकता क्षेत्रेषु विचारं करिष्यन्ति। अस्मिन् अवसरे अभिज्ञानं, भुक्तिः, कर्गदरहित शासनम्, आंकिकीय कृषिः, शिक्षा कौशलं च, स्वास्थ्य सेवा, भारतस्य आंकिकीय यात्रा च इत्यादिषु 14 विशिष्टेषु आंकिकीय क्षेत्रेषु भारतस्य यात्राक्रमदर्शिका विशेष प्रदर्शनी अपि भविष्यति। भारतस्य G20 इत्यस्य अध्यक्षतायाः अन्तर्गतं सुप्रीम ऑडिट इंस्टीट्यूट 20 इत्यस्य कार्यव्यापृति समूहस्य उपवेशनम् अद्य प्रभृति गोवा राज्ये भविष्यति। सम्मेलनम् एतत् जून मासस्य 14 दिनाङ्कं यावत् आयोजितं भविष्यति। भारतस्य नियन्त्रक महालेखा परीक्षकः गिरीश चंद्र मुर्मुः G20 SAI इत्यस्य समूहस्य अध्यक्षरूपेण उपवेशने उद्घाटन कार्यक्रमम् उद्बोधयिष्यति। G20 इत्यस्य देशानां SAI प्रतिनिधिमण्डलम्, अतिथयः, अन्ताराष्ट्रिय संघटनं, कार्यव्यापृति समूहाः अपि च अन्ये आमन्त्रिताः सदस्याः SAI 20 इत्यस्मिन् सम्मेलने भागं भजिष्यन्ति। ऑस्ट्रेलिया, ब्राजील, इंडोनेशिया, कोरिया गणराज्यस्य, रूस, तुर्की, बांग्लादेश, मिस्र, मॉरिशस, नाइजीरिया, योमान, स्पेन, संयुक्त अरब अमीरात, मोरक्को, पोलैंड देशानां सम्बद्धाः सदस्याः व्यक्तिगत रूपेण अस्मिन् सम्मेलने भागं भजिष्यन्ति। अस्मिन् सम्मेलने मुख्यरूपेण सामुद्रिकार्थव्यवस्था, उत्तरदायित्वपूर्णा कृत्रिम बुद्धिमत्ता इत्येतयोः उपरि दृष्टि भविष्यति। भाजपा दलस्य राष्ट्रीय अध्यक्षः JP नड्डा अद्य हिमाचल प्रदेशस्य यात्रायां भविष्यति। अस्मिन् क्रमे सः नूरपुर जनपद स्थितं भाजपा दलस्य कार्यालयं गमिष्यति, यत्र सः जनपदद्वयस्य भाजपा कार्यालयोः दृश्यश्रव्य परान्तर्जाल माध्यमेन उद्घाटनं करिष्यति। अस्मिन् अवसरे केन्द्रीय सूचना प्रसारण मन्त्री अनुराग सिंह ठाकुरः अपि उपस्थितः भविष्यति। स्वकीयायां यात्रायां भाजपा दलाध्यक्षः JP नड्डा जसूर चौक इत्यत्र एकां जनसभां संबोधयिष्यति। इतः परं सः अनुराग सिंह ठाकुरः च कांगड़ा जनपदे माता ज्वालाजी इत्येतस्याः मन्दिरस्य, माता ब्रिजेश्वरी इत्येतस्याः मन्दिरस्य अपि दर्शनं करिष्यतः। अपरत्र भाजपा दलाध्यक्षः अद्य हमीरपुरे पूर्व मुख्यमन्त्रिणं प्रेम कुमार धूमलं मेलिष्यति। सममेव JP नड्डा हमीरपुरे केन्द्रीय समूहेन सह अपि उपवेशनं करिष्यति। गुजरात राज्ये विपर्जोय चक्रवात कारणात् सञ्चेतना जून मासस्य 15 दिनाङ्के अपराह्नं यावत् कच्छ तटम् अतिक्रान्तं स्यात्। एतेन चक्रवातेन प्रभावितक्षेत्रेषु सुरक्षितस्थाने भवितुं जनाः आहूताः। ऋतुविभागपक्षतः अरब सागरे मत्स्यपालनं जून मासस्य 15 दिनाङ्कं यावत् पूर्णतः निरसनाय आह्वानम्।
पश्चिमबंगाले पंचायत निर्वाचन संबद्ध हिंसायाः घटनायां विषये निर्मितम् एकं जनसञ्चार माध्यमिकं प्रतिवेदनं दृष्ट्या राष्ट्रीय मानवाधिकार आयोगेन स्वतः संज्ञानं गृहीतम्। जनसञ्चार माध्यमिकस्य प्रतिवेदनस्य अनुसारेण राजनीतिदलानां जनाः अत्र लक्ष्यीकृतवन्तः सन्ति। आयोगेन स्वकीयम् अन्वेषण विभागीय महानिदेशकं विशेष मानवाधिकार पर्यवेक्षक रूपेण प्रतिनियोक्तुं निर्णयः कृतः अस्ति। पर्यवेक्षकः राज्य निर्वाचनायोगेन सह परामर्शं कृत्वा संवेदनशील क्षेत्राणाम् अभिज्ञानं करिष्यति यत्र पंचायत निर्वाचन संबद्ध हिंसायाः संभावना अस्ति अथ च घटनानां विषये प्रत्यक्षतः सूचनाः प्रदास्यन्ति। भारतीय महिला हॉकी दलेन कनिष्ठवर्गीयः ऐषमः एशिया चषकः विजितः। अन्तिमे निर्णायके च द्वन्द्वे भारतेन दक्षिण कोरिया दलं 2-1 इति गोलाङ्कान्तरालेन पराजितम्। भारतीय दलेन एतस्यां प्रतियोगितायां भव्यं प्रदर्शनं कृतम्। उपान्त्यस्पर्धायां भारतेन जापान देशः पराजितः आसीत्। अथ ह्यः दक्षिण कोरिया विरुद्धम् अपि दलं दृढतरम् एव दृष्टिं गतम्। भारतस्य विजये प्रमुखां भूमिकां निर्वहन्त्यौ अन्नुः नीलमः च एकं गोलाङ्कं कृतवत्यौ। भारतीय महिला हॉकी दलेन कनिष्ठवर्गीय चषक प्रतियोगिता विजिता। एतत् आलक्ष्य प्रधानमन्त्रिणा नरेन्द्र मोदिना ट्वीट सन्देशद्वारा भारतीयं दलम् अभिनन्दितम्। तेन लिखितं यत् भारतीय क्रीडिकाभिः अपार दृढ़ता प्रतिभा कौशलं सामूहिक कार्यं च समग्रतः दर्शितम्। अनेन विजयेन अस्माकं देशः अतीव गौरवान्वितः जातः। ताभ्यः अग्रवर्ती प्रयासार्थं शुभकामनाः। ऐषमः फ्रेंच ओपन इत्येतस्याः टेनिस प्रतियोगितायाः अन्तिमे द्वन्द्वे सर्बिया देशस्य टेनिस क्रीडकः नोवाक जोकोविच इत्येषः रोमाञ्चपूर्णं विजयं प्राप्तवान्। सः कैस्पर रूड इत्येतं 7-6, 6-3, 7-5 इत्यङ्क समर्जयन् पुरस्सरं पराजितवान्। एतेन विजयेन जोकोविच इत्येषः राफेल नडाल इत्यस्य 22 संख्याकां ग्रैंड स्लैम विजयरूपां कीर्तिम् अतिक्रान्तवान्। जोकोविच इत्येतेन ऑस्ट्रेलियन ओपन विम्बल्डन इति प्रतियोगिता द्वयं तावत् पूर्णतः एव क्रमशः 10 वारं 7 वारं च विजितवान् अस्ति। भारतीयं क्रिकेट दलं पुनः विश्व निकष प्रतियोगितायाः अन्तिमे द्वन्द्वे पराजयं प्राप्तवत्। अनेन हि भारत दलेन सह कोटि भारतीयानां विजयाशा पुनरपि भग्ना अभवत्। ऑस्ट्रेलिया दलेन भारतीय दलस्य कृते 44,400 धावनाङ्काः विजयाय निर्धारिताः आसन्, परं भारतीय दलम् अन्ततः 9,200 धावनाङ्कैः पराजितम् अभवत्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।